विषयः अद्वैतसूत्रप्रस्थाने रचनानुपपत्त्यधिकरणम्। प्रस्तोता श्रीकेशव अवधानी मत्तूरुग्रामः। अत्र प्रतिपाद्यविषयाः प्रथमतः उपोद्घातः, तत्र च परपक्षप्रतिक्षेपसमर्थनं, साङ्ख्यानां पूर्वपक्षः, अनन्तरं प्रथमसूत्रं एतदधिकरणस्थं यत्र साङ्ख्यानां पूर्वपक्षवर्णनं, तैश्च अचिद्दृष्टान्तः, तत्र चेतनाधिष्ठिते चोद्यम् इत्यादि प्रस्तूयते। तदनु काचन युक्तिः, चकारार्थः, प्रवृत्तेश्च इत्यंशात् निराकरणं, तत्र हेतुः इत्यादि प्रतिपाद्यते। पुनश्च पूर्वपक्षिणा कश्चन आक्षेपः प्रवर्तते, प्रवृत्तिविषये विचारः प्रवर्तते, अनन्तरम् आक्षेपस्य समाधानं, पुनश्च निर्णयः, प्रसङ्गात् चार्वाकमतस्यापि खण्डनं क्रियते। एतदनन्तरम् आत्मविषयकविचारः कश्चन प्रस्तूयते, आत्मस्वरूपविषये, प्रवृत्तिविषये च। तत्र च केचन प्रश्नोत्तराणाम् आवश्यकता, अनन्तरम् अविद्यावादश्च प्रस्तूयते। एतदनु पयोम्बुवच्चेत् तत्रापि इति सूत्रम्, उपसंहारदर्शनात् इत्यादि सूत्रम्, एवं व्यतिरेक अनवस्थितेश्च इत्यादीनां विवरणं क्रियते। अनन्तरं तृणादिवत् इति सूत्रस्थ विषयविचारः, अभ्युपगमेप्यर्थाभावात् इति सूत्रविषयः, अनन्तरं प्रयोजनाभावस्य विस्तरेण विवरणं च क्रियते। अनन्तरं साङ्ख्ये प्रयोजनविकल्पाः विमृश्यन्ते। अनन्तरं पुरुषाश्मवदिति सूत्रस्य विचारः प्रवर्तते। तदनु अङ्गित्वानुपपत्तेश्च अन्यथानुपपत्तेश्च न्यशक्तिवियोगात् इत्यादि सूत्राणां विचारः प्रवर्तते। यत्पर्यन्तं रचनानुपपत्त्यधिकरणविषयः समाप्यते, तदनन्तरम् अन्यः कश्चन विषयः अद्वैतवेदान्तगतः प्रस्तूयते। तत्र आत्मेति तूपगच्छन्ति ग्राहयन्ति च इति सूत्रस्य विवरणं। तत्र आत्मशब्दार्थः जीवेश्वरयोर्विवेकश्च प्रतिपाद्यते। तदनन्तरं प्रतीकोपासनवत् इति विचारः। तत्र सिद्धान्तः ईश्वरः आत्मा इति च प्रस्तूयते। तदनन्तरं गुणे विरोधपरिहारः क्रियते। तत्र औपाधिकं मिथ्यात्वम् इति प्रतिपाद्य वेदानामपि तत्त्वं सम्भाव्यते इति प्रस्तूयते। अन्ते अज्ञानविषयकः कश्चन प्रश्नः सामान्येन उत्थितः विमृश्य समाधीयते।